हरि ओम मा इदानीं समये सामत्र स्वागतं विधीयते तावत् स्नातकोत्तर पाठशालायां ऐभोमित्राणि छात्राश्च अद्यतनीयः यः पाठः वर्तते स तु आचार्य भास्कराचार्य विरचितः सिद्धान्त शिरोमणि ग्रन्थात् उद्धृतः वर्तते। अस्मिन् षष्ठे पाठे तावत् यः पठनीयः विवेचनीयः विषयः वर्तते स वर्तते ब्राह्ममानम् इति, अर्थात् ब्रह्मसम्बन्धितं यजमानविशेषं वर्तते तदेव ब्राह्ममानम् इति अस्माकं शास्त्रेषु अङ्गीकृतं वर्तते। सिद्धान्तशिरोमणौ आचार्यभास्करेण तावत् मानानां चर्चा तावत् विस्तृतरूपेण परिकल्पिता वर्तते, तस्मिन्नेव उपक्रमौ ब्राह्ममानम् अपि एकं भवति। अस्य पाठस्य तावत् उद्देश्यानि सन्ति, अर्थात् यः छात्रविशेषः अयं पाठः पठिष्यति तावत् ब्राह्ममानकलने चतुरः भविष्यति, अर्थात् ब्राह्ममानकलने ब्राह्ममानसंसाधने च स चतुरः भविष्यति। एवमेव पाठस्यास्य साहाय्येन तावत् अङ्कगणनायां दक्षता आगमिष्यति, अर्थात् अङ्कगणनायाः या परम्परा अस्माकं शास्त्रेषु गृहीता वर्तते, बृहत् परिमाणपरिणात्मकं मानं स्वीकृतं च वर्तते। बिग् इण्टीजर् इति पदेन यस्य आङ्ग्लभाषायां प्रयोगश्च अस्माभिः क्रियते तस्मिन् क्रियायां तस्मिन् गणिते वा दक्षा भविष्यति। एवमेव सृष्ट्यादारभ्य प्रलयपर्यन्तविवेचने स दक्षः भविष्यति, अर्थात् सृष्टेः परिकल्पना अस्माकं शास्त्रे केन प्रकारेण प्रतिपादितं वर्तते, कथं च प्रलयस् इत्यस्य परिकल्पना च कृता वर्तते आचार्येण, एतस्मिन् कर्मणि तावत् स दक्षः भविष्यति। ज्योतिषशास्त्रं तावत् प्रयोगविज्ञानं वर्तते, गणितीयपरम्पराया आधारितमिदं शास्त्रं च वर्तते। तावत् ब्रह्मकालखण्डस्य पर्यायभूतमिदं वर्तते, तस्य प्रमाणसंसाधने स जातकः स छात्रः स ज्योतिषानुरागी च निपुणः भविष्यति। अयि भो मित्राणि, विचारणीयोऽयं विषयः यत् ज्योतिषशास्त्रं कालविधानशास्त्रं वर्तते। कालस्य कीदृशाः पक्षाः सन्ति, कालस्य कीदृशं स्वरूपं च वर्तते, कालस्य तावत् भेदं कथम् अस्माकं शास्त्रे अङ्गीकृतं वर्तते, भेदानां ज्ञानं कथं च अस्माभिः कर्तुं शक्यते, एतत् सर्वमपि यत्र प्रतिपादितं वर्तते। शास्त्रेस्मिन् कालस्य विचार एव मुख्यत्वेन क्रियते तावत्। अतः कालमहिमाप्रसङ्गे यथा विपश्चितैः प्रतिपादितं कालः सृजति भूतानि, कालः संहरति प्रजा, कालो जगद्भक्षकः, अयं कालः कुत्रचित् संहारकारकरूपेण कुत्रचित् सृष्टिकर्तारूपेण च प्रतिभाति। अयं तत्र अत्र अनेनैव सिद्धो भवति यः कालः सृष्टिकर्ता सृष्टिहर्ता उभयोः रूपे तावत् तिष्ठति, यथा सूर्यसिद्धान्ते स्वीकृतं वर्तते लोकानाम् अन्तकृतकालः कालोऽन्यः कलनात्मकः, स द्विधा स्थूलसूक्ष्मत्वान् मूर्तश्चामूर्तमुच्यते, अर्थात् द्विधा कालस्य विभाजनं तत्र अस्माकं सौरग्रन्थकारेण प्रतिपादितं वर्तते। एकस्तु सकलभूवत् भुवनानां संहारकारकः अखण्डो अनन्तश्च कालः, अन्यः यः कालः भवति स तु गणनात्मकः भवति। जैः तावत् येन प्रकारेण येन माध्यमेन तावत् लोकैर्ज्ञातुं योग्यः वा गणनात्मकः भवति, शास्त्रेस्मिन् गणात्मकालस्यैव व्यवहारः अस्माभिः कर्तुं शक्यते। स द्विधा स्थूलसूक्ष्मत्वात् मूर्तश्चामूर्तमुच्यते, अनेन प्रकारेण तस्य अर्थात् गणनात्मककालस्यापि तत्र गणनात्मककालोऽपि द्विधा विभज्य तावत् मूर्तामूर्तभेदेन शास्त्रेषु अङ्गीकृतं वर्तते। तत्र यदि मूर्तामूर्त इत्यस्य विचारः अस्माभिः क्रियते चेत् भास्कराचार्येण सिद्धान्तशिरोमणौ प्रतिपादितं यत् यो अक्षोर्निमेषस्य खराम भागः सतत् परस्तच्छत भाग उक्ता तृतिर्निमेषैर्धृतिभिश्च काष्ठा तत्त्रिंशता सद्गणकैः कलोक्ता। एवं तत्र यदि स्थूलकालस्य विवेचनम् अस्माभिः क्रियते
तर्हि नवधा विभज्यते हि एवं प्रतिपादितं वर्तते यत् ब्राह्मं दिव्यं च पवित्रं प्रजापत्यं च गौरवं सौरं च सावनं चान्द्रं मार्चान् मार्चं मानानि वै नव एवं सूर्यसिद्धान्ते प्रतिपादितं वर्तते। अर्थात ब्राह्मं मानं दिव्यं मानं पैतृमानं प्रजापत्यमानं अनेन प्रकारेण नौविध कालमानानि अस्माकं शास्त्रे स्वंगीकृतानि सन्ति। एषु मानेषु प्रथमं यदमानं सुकृतं वर्तते तदेव ब्राह्ममानम् इति। अर्थात ब्रह्मसम्बन्धितं यदमानं ब्रह्मनाम कालस्य कालखण्डः इति। अत्र ब्रह्मपदेन कालखण्डस्यैव विवेचनम् अस्माकं शास्त्रे कृतं वर्तते सुकृतं च वर्तते। अद्यतनीयः अयमेव पाठः तावत् वर्तते। ब्राह्ममानस्य चर्चा सर्वेषु सिद्धान्तग्रन्थेषु प्राप्यते। पश्यन्तु तावत् सूर्यसिद्धान्ते ब्राह्मं दिव्यं तथा पैत्रं प्राजापत्यं च गौरवम् एवमेव भास्कराचार्येण एवं पृथग्मानवदैवजैव पैत्राक्षसौरेन्द्रसामनानि ब्राह्मं च कालेन मम प्रमाणं गृहस्थ साध्यामनुजैः समानात् किमपि अन्तरम् अत्र दृश्यते। आचार्यभास्करेण तावत् अन्तिमे माने ब्राह्म इत्यस्य चर्चा क्रियते। यद्यपि सौरसिद्धान्तकारेण सूर्यसिद्धान्ते ब्राह्मं प्रथममेव प्रतिष्ठितं वर्तते। उभयो सिद्धान्तयो मध्ये कश्चन तावत् भेदः वर्तते। अस्य भेदस्यापि अध्ययनम् आचार्यैः क्रियते। एतस्य अयमपि तावत् विचारणीयसिद्धान्तविशेषं वर्तते। आचार्य श्रीपतिना सिद्धान्तशेखरे पैतामहं दिव्यमथासुरश्च पैत्रं तथा मानुसमानग्रन्थात् इत्यादिना प्रतिपादितं वर्तते। अयि भो मित्राणि, यदि विचार्यते यत् किमिदं ब्राह्ममानम् इति, यदि एतादृशी विचिकित्सा मनसि समुद्भवति तत्र व्युत्पत्त्या एतस्य उत्तरं यद् ब्रह्मण इदं मानं ब्राह्ममानम् इति। अर्थात् ब्रह्मसम्बन्धितं यद् मानविशेषं यथा मया पूर्वमेव प्रतिपादितं, वस्तुतः ब्रह्मा एव जगतः कर्तृरूपेण सर्वेष्वपि शास्त्रेषु सुकृतं वर्तते। युगशास्त्रम् इति ब्रह्मदिवसस्य चर्चा दोषीशास्त्रे प्राप्यते। यद्यपि पुराणेष्वपि इदं वर्णनं प्राप्यते, यथा सूर्यसिद्धान्ते भवन्तः पश्यन्तु इत्थं युगशास्त्रेण भूतसंहारकारकः कल्पो ब्रह्ममहाप्रोक्तं सर्वरीतस्य तावति। युगसहस्रेण भूतकारकः यः कल्पः तिष्ठति तदेव ब्राह्मा, अर्थात् ब्रह्मणः अहः वर्तते, ब्रह्ममानं वर्तते। येन प्रमाणं येन प्रकारेण दिवा प्रमाणं तस्य प्रतिपादितं वर्तते तथैव सर्वरि प्रमाणमपि गृहीता वर्तते। तावती प्रमाणा एव सर्वरि भवति, अर्थात् भूतसंहारकारकस्य ब्रह्मणः अहः युगशास्त्रेण इव सम्पद्यते। अतः कस्मिन्नेव दिने यदा ब्रह्मणः शयनात् जागर्ति तदा सृष्टिः भवति, एतादृशी परिकल्पना अस्माकं शास्त्रे स्वीकृता वर्तते। अतीव प्राचीना इयं परम्परा वर्तते, अयं सिद्धान्तश्च वर्तते। एवं च यदा ब्रह्मणः शयनं करोति तदा प्रलयः भवति, अर्थात् ब्राह्मं लयं ब्रह्मदिनान्तकाले, एवमपि प्रतिपादितं वर्तते। अनयोर्मध्ये एव सृष्टिः सञ्चलति तावत्, अर्थात् ब्रह्मणः दिवसादारभ्य ब्रह्मणः रात्रिपर्यन्तम् अनयोर्मध्ये एव तावत् सृष्टिः सञ्चलति। सृष्टेः परिकल्पना च अस्माभिः कर्तुं शक्यते, ग्रहाणां फलान्यपि भवन्ति। अतः सृष्टिसंहारकयोः ज्ञानार्थं च फलदेशार्थमपि ब्राह्ममानस्य प्राधान्यम् अर्थात् प्रभूतमयं सिद्धान्तस्यापि अध्ययनं अस्माभिः स्वयमेव करणीयं तावत्। ग्रहाणाम् अध्ययनमपि अनेनैव मानेन भवति, अर्थात् ब्रह्ममानस्य ज्ञानम् अवश्यमेव करणीयं। कथमिति कहनीति, ब्रह्ममाने अपि एकस्मिन् ब्रह्ममाने कल्पे प्रमाणे तावत् युगदिनं युगभगणः युग अन्यान्यपि बहूनि मानानि ब्रह्मणः प्रमाणे एव प्रतिपादितानि सन्ति। यदि ब्राह्ममानस्य परिकल्पना अस्माभिः क्रियते चेत् तत्रापि बहूनि पारिभाषिकपदानि आगच्छन्ति, यथा रविश्चक्रभोगोर्कवर्षप्रदिष्टं दुरात्रं च दैवासुराणां तदेव रवीन्द्रोः ज्योतिषञ्जतिर्जावदन्या विधुर्मासयितच्च पैत्रं दुरात्रं प्रभृतयः बहवः श्लोकाः तत्र जायन्ते।
एवमेव मनुपदेन किं व्यवह्रियते तावत् रविश्चक्र भर्गोर्कपर्स प्रदिष्टम् इत्यादि मानिन तावत् एवं नवजुगानां सप्तति सैका मन्वन्तरम् इहोच्यते दिनं दिने सस्य जतुत्र दर्शने तमीतमोहन्तुर दर्शने सति अनेन प्रकारेण बहूनां श्लोकानां पारिभाषिकपदानां सङ्ग्रहोऽपि अस्माकं शास्त्रे गृहीतं वर्तते। युगस्य परिकल्पना भवन्तः पश्यन्तु तावत् सौरमानेन एकस्मिन् सौरवर्षे तावत् सावनदिनानि कीदृशानि भवन्ति, कीदृशं वर्षं च स्वीकृतं वर्तते, चतुर्युगाणां परिकल्पना च कथं कृतं वर्तते, तेनैव माध्यमेन ब्रह्मणः प्रमाणम् अपि अस्माभिः परिज्ञायते। यदि वृत्तचित्रम् अस्माभिः सन्दृश्यते पश्यन्तु भवतां पुरस्तात् तावत् दृश्यते, तावत् मानानामध्ययनं क्रियते चेत् स्थूलसूक्ष्मभेदेन तावत् भेदद्वयम् उपस्थाप्यते उपजायते अस्माकं समक्षं। सूक्ष्मं तु सूक्ष्मं भवत्येव, स्थूलमानस्य तावत् नोविधकालमाने विभाजनम् आचार्यैः कृतं। यद्यपि एकेनैव मानेन सौक्ष्मरीत्या गणना कथं केन प्रकारेण कर्तुं शक्यते एतस्य कृते तावत् नोभिर्विभाजनम् आचार्येण कृतमिति। सौरमानेन सौरक्रिया यत्किमपि कार्यं भवति चान्द्रमानेन न भवितुम् अर्हति, श्रावणेनैव तत् सम्बन्धितं च न वर्तते, गौरवमानं केवलं गुरुणा एव सम्बन्धितं वर्तते। अनेन प्रकारेण प्रजापत्न्यं समुद्भवः मनवः सन्ति, प्रजापत्यमानमपि स्वीकृतं वर्तते। पितॄणां या व्यवस्था अस्माकं शास्त्रे प्रतिपादिता वर्तते स तु पितृमानं देवं दिव्यम् इति, अर्थात् देवानामिदं दिव्यम्। एतस्मिन्नेव उपक्रमे तत्र सौरग्रन्थकारेण मन्ये तावत् प्राथम्येन ब्राह्ममालं प्रकल्पितं वर्तते। यदि एवं अस्माभिः दृश्यते चेत् तस्य स्वरूपं कीदृशं भवति तर्हि पश्यन्तु, खखाभ्रदन्तसागरैर्जुगाग्नि युग्मभूगुणैः क्रमेण सूरजवत्सरैः कृतादयो युगाङ्घ्रयः, युगाङ्घ्रया युगपदान्यपि भवन्ति। एवमेव स्वसन्ध्यकातदंसकैर्निजार्कभागसंमितैः द्युतास्ततद्युतौ युगं व्रदाब्धयोदुयतायतः। अनेन प्रकारेण मनूनां व्यवस्था, युगानां व्यवस्था एतस्मिन्नेव उपक्रमे दिनं सरोजजन्मना निशा च तत्प्रमाणिका यथा पूर्वमपि प्रतिपादितं वर्तते सर्वरितस्य तावत् इत्यादि पदेन। एवमेव युगाब्दे कृताब्दैः समा तत्र मनूनां सन्धयः अपि परिकल्पिताः वर्तते, कृताब्दैः समः परिकल्पिता वर्तते अस्माकं शास्त्रे। एवं सतायुः सतानन्द एवं प्रदिष्ठ तदायुर्महाकल्प इत्युक्तमाद्येः यतः अनादिमाने सकालः ततोऽहं न विद्म्यत्र पद्मोद्भवादि गतास्तान्। एवं भास्करेण तावत् मन्ये तावत् व्यङ्गरूपेण किमपि यत्र प्रदर्शितं वर्तते, किमपि च प्रतिपादितं वर्तते। यदि एतस्य अध्ययनम् अस्माभिः क्रियते यत् लक्षचतुष्टयेन द्वात्रिंशत्सहस्राधिकेन रविवर्षेण चतुर्गुणेन एवं त्रिगुणेन द्विगुणेन एकेन तत् क्रमशः कृतादयः कृतादीनां सौरवर्षेषु मानानि सिद्ध्यन्ति तावत् इति युगचरणपदेन युगपदेन च व्यवहृताः वर्तन्ते अस्माकं शास्त्रेषु। एवमेव तैः तावत् चतुर्जगैः एकसप्तत्यामितो एको मनुः तिष्ठति, एवं चतुर्दश मनवः सन्ति ब्रह्मणः अहनि, एवं पञ्चदश तावत् तेषां सन्धिरपि वर्तन्ते। अनेन प्रकारेण यदि अत्र अस्माभिः विचार्यते चेत् प्रमाणिका छन्दसि भास्कराचार्येण यादृशं सुष्ठु सम्यक्तया वर्णनं च कृतं तत्तु अतीव श्लाघनीयं वर्तते। साहित्यदिशा येन प्रकारेण छन्दसि तावत् प्रयोगमिदं प्रतिपादितं वर्तते वस्तुतः अस्माभिः दृश्यते अत्र। एवं कृताब्धिः तुल्यं भवति तत्र अनूनां श्रद्धयः, अनेनैव मानेन तावत् ब्रह्मणः आयुषः प्रमाणं शतवर्षात्मकं स्वीकृतं वर्तते। तस्य परिकल्पना आचार्येण महाकल्प इति नाम्ना व्यवह्रियते क्रियते च। यदि गणितक्रियया दृश्यते भवतां समक्षं तावद् पश्यन्तु दिव्यदिनसंज्ञकं कथं भवति, अर्थात् षष्ट्युत्तरत्रिशत् दिनानि एव एकवर्षपरिमितानि भवन्ति, तदेव दिव्यदिनमिति। एवमेव
यथास्माकं दिव्यदिनं भवति तथैव तेषामपि तैः मानैः तेषां वर्षमपि भवति। एवमनेन प्रकारेण द्वादश तावत् शतपरिमितं वर्षं कलियुगस्य मानं भवति, अर्थात् दिव्यवर्षरूपेण अत्र गणना प्रतिपादिता वर्तते। पश्यन्तु तावत् अनेन प्रकारेण सौरवर्षस्य गणना अस्माकं शास्त्रे कृता वर्तते, एवं च त्रेतासंज्ञको युगचारणः तस्य मानं कीदृशं प्रतिपादितं वर्तते, एवं च द्वापरसंज्ञकः यः तृतीयः युगचारणः, एवं च कलिसंज्ञकः यः चतुर्थयुगचारणः। अनेन प्रकारेण तेषां युगादीनां संध्यांशसहितं तावत् मानं च प्रतिपादितं वर्तते। यदि एतस्य मानसंसाधनम् अस्माभिः क्रियते, यत्कृतादौ संध्यावर्षाणि कियत् मितानि भवन्ति, कृतान्ते संध्यांशः कियत् परिमितं, त्रेतादौ संध्यावर्षाणि, त्रेतान्ते संध्यान्तः, अनेन प्रकारेण द्वापरान्ते कल्यन्ते च सन्धिप्रमाणानि भवतां पुरस्तत् तावत् दृश्यन्ते। अनेनैव क्रमेण एकस्मिन् तावत् अनेन प्रकारेण युगसहस्रात्मकं ब्रह्मणः दिनं भवति। अस्मिन्नेव ब्रह्मदिने एकसप्ततिमहायुगानाम् एकः मनुः भवति, एवं च एकस्मिन् कल्पे चतुर्दशमनवः भवन्ति, यथा चतुर्दशमनूनां नामानि भवतां समक्षं तावत् वर्तन्ते। पश्यन्तु तावत् स्वयंभुवः, स्वारोचिषः, उत्तमः, तामसः, रैवतः, चक्षुषः, वैवस्वतः, सावर्णिः, अनेन प्रकारेण तावत् चतुर्दशमनवः मौत्प्रभृतयः सन्ति। एतस्य चर्चा च स्वयमेव भास्कराचार्येण स्वयंभुवो मुनुरभूत् प्रथमस्ततो मे स्वारोचिषोत्तमस्तामस रैवताख्य इत्यादि पदेन तावत् क्रियते। तत्र मनूनां सन्धयः तु कृताब्धिः समा भवति, अतः चतुर्दशमनूनां पञ्चदश सन्धयः परिकल्पिताः सन्ति, यस्य मानं तावत् कृतयुगतुल्यमिव स्वीकृतं वर्तते आचार्येण। तावत् यदि एतस्य अनेन प्रकारेण गणितक्रिया अस्माभिः एतस्य अनेन क्रियते चेत् सन्धिमानसहितमेव एकसहस्रपरिमितं महायुगं समायाति एकस्मिन् ब्रह्मदिवसे तावत्। अनेन प्रकारेण कल्पद्वयात्मकं ब्रह्मण अहोरात्रं सञ्जायते सर्वरि तस्य तावत् इत्यादि पदेन। अनेनैव मानेन ब्रह्मणः आयुषः तत्र वर्षशतमपि प्रतिपादितं वर्तते, यथा सतायुः सतादन्द एवं प्रदिष्टः तदायुः महाकल्प इत्युक्तमाद्येः एवम्, अर्थात् तस्यायुः महाकल्प इति पदेन प्रतिपादितं वर्तते। पश्यन्तु तावत् विष्णुपुराणेऽपि एतादृशीव परिचर्चा तत्र लभते। निजे नैव तु मानेन आयुर्वर्षशतं स्मृतं, तत्परार्थं तदर्थं तु परार्थम् अभिधीयते, यथा सङ्कल्पादौ अस्माभिः परियोज्यते ब्रह्मणः अहनि द्वितीयपरार्धे श्रीश्वेतवाराः कल्पे वैवस्वतमन्वन्तरे इत्यादि सङ्कल्पेऽपि एतस्यैव मानस्य तावत् प्रयोगम् अवलम्ब्य अस्माभिः किमपि संस्कारविशेषम् अथवा कर्मकाण्डेषु एतस्य प्रयोगस्तावत् अस्माभिः क्रियते। यदि ब्रह्मणः गतायुः प्रसङ्गे आचार्यभास्करस्य सिद्धान्तस्य अध्ययनम् अस्माभिः क्रियते चेत् स्वरूपं किं भवति, किमपि व्यङ्गरूपेणापि तत्र भास्करेण प्रतिपादितं, तस्य समाधानमपि स्वयमेव करोति। पूर्वं तैः आक्षेपरूपेण तावत् आक्षिपति तावत् कीदृशं पश्यन्तु तावत् यथा वर्तमानस्य कस्यायुषोर्धं गतं सार्धवर्षाष्टकं केचिदुचुः भवत्यागमः कोऽपि नास्योपयोगो ग्रहा वर्तमानद्युदात्तात् प्रसाद्य, अर्थात् कस्य नाम ब्रह्मणः इति, अर्धम् आयुषं गतम् एवं तत्र आयुषोर्धमितं तस्य शेषकल्पोऽयमादिमः यथा प्रतिपादितं वर्तते। एवं सूर्यसिद्धान्त तादिषु ग्रन्थेषु मन्ये तावत् प्रतिपादितं वर्तते यत् पञ्चाशत् वर्षाणि व्यतीतानि ब्रह्मणः, एवं केचित् आचार्याष्टवर्षाणि अपि मन्यन्ते। अस्मिन् विषये तावत् आचार्यभास्करेण प्रतिपादितं यत् यतः अयं कालः वस्तुतः अनादिमान्, अर्थात् न आदौ ज्ञातमस्ति न तु एतस्मादेव कारणात् इयन्तः तावत् पद्मोद्भवः गताः अहं न वेदमि। अत्र आचार्येण यथा उक्तं
ये पद्मोद्भवः गतः तान् अहं न वच्मि इत्यत्र यदि विचार्यते चेत् सिद्धान्तः यः स्वीकृतः वर्तते वस्तुतः अयं काल अनादिः वर्तते। आद्यन्तसमये न कोऽपि वक्तुं शक्यते यत् वास्तविकी न कियन्मितः कालः व्यतीतः। अत एव ये पूर्वं पद्मोद्भवः गतः तान् अहं न जानामि। कथमिति? तैः उक्तं यत् यथा वर्तमानस्य कस्याय सूर्धं गतं सार्धवर्षाष्टकं केचिदूचुः भवत्यागमः कोऽपि नास्योपयोगो ग्रहा वर्तमानात् ज्ञातात् प्रसाद्य। अर्थात् वर्तमान ब्रह्मणः दिनाद् एव ग्रहाणं संसाधनं कर्तव्यं, तत्र कियन्तः पद्मोद्भवः गतान् इत्यस्य प्रयोगो नास्माभिः रोचते तावत् मन्ये तावत्, मह्यं न रोचते एवम् आचार्येण उच्यते। अर्थात् ब्रह्मणः आयुषः अर्धं व्यतीतं केनचिद् आचार्येण तावत् सार्धवर्षाष्टकमिव गृहीतम्। आचार्येण स्वयम् उच्यते यत् अत्र कोऽपि आगमप्रमाणं तत्र स्यात्, परन्तु वर्तमानद्यूतात् एव ग्रहणं संसाधनम् अस्माभिः क्रियते चेत् सङ्ख्यावबोधने न कापि हानिः तत्र भवति इति। अर्थात् सङ्ख्याज्ञाने अर्थात् ये पूर्वं पद्मोद्भवः गतां तेषां संयोजनं वियोजने वा न कोऽपि लाभः अत्र भवति इति एवम् आशयः अत्र प्रतीयते तावत्। एवमेव ब्रह्मणः दिनान्तौ दिनान्ते च संसारस्य स्थिरपि नैव भवति, अतः तत्र ग्रहणां गतिस्थ्यादीनां चर्चा अप्रासङ्गिको मत्वा आचार्येण एवं तावत् एवम् उच्यते यत् कथम् एतस्य संयोजनं वियोजनं वा अस्माभिः क्रियते। तत्र उच्यते यतः सृष्टिरेषां दिनादौ दिनान्ते लयस्तेषु सत्येव तच्चारचिन्ता अतो युज्यते कुर्वते तं पुनर्जेप्य सत्येष्टु तेभ्यो महद्भ्यो नमस्तु। अयमपि व्यङ्गरूपेण अर्थात् तेभ्यो महद्भ्यो नमस्तु, अर्थात् अयं यत् सिद्धान्तविशेषं यैः स्वीक्रियते मन्यते च तेभ्यो महद्भ्यो नमस्तु, अहं नमामि तावत्। कीदृशः तावत् वस्तुतः बहवः तत्र अस्मिन् उपरि विचारणीयाः पक्षाः अपि सन्ति। यदि उपपत्तिप्रसङ्गे अस्माभिः दृश्यते कथम् अनेन प्रकारेण ब्रह्मदिवसप्रमाणं विस्तृतं स्वीकृतं च वर्तते, कथम् एवं भवति? तर्हि सूर्यदर्शनमिव दिनं भवति तथा अदर्शने सति रात्रि इति परिभाषा प्रतिपादिता वर्तते। दिनं दिने सस्य यत्र दर्शने तमी तमोहं दुर्दर्शने सति। एवं यदि एतस्य विचारः अस्माभिः क्रियते चेत् यावत्कालपर्यन्तं सूर्यस्य दर्शनं करोति तावत्कालपर्यन्तं ब्रह्मणः दिनं भवति, अन्यथा रात्रि। अन्यैव परिभाषया तावत् कल्पादितो कल्पान्तं यावत् सूर्यदर्शनं ब्रह्मणो भवति। वस्तुतः नाडीव्रतात् दक्षिणस्यां रविर्गमनं परं क्रान्ति चतुर्विंशत्यंशात्मकं भवति। अत्रादौ इदं विचार्यते भूमौ कियन्मितायां दृष्टि उत्सृतौ सततं रविदर्शनं सम्भवति, अस्य साधनं क्षेत्रेण तावत् क्रियते। पश्यन्तु तावत् कीदृशम् अस्य स्वरूपं भवति। भूबिम्बस्य केन्द्रं भू अर्थात् भूगर्भक्षितिजं सुकृतं वर्तते। प्रीपदेन तावत् पृष्ठस्थानं सुकृतं वर्तते। दृप्रीपदेन दृग्गौचं वर्तते। द्रिपदेन दृष्टिस्थानं रवि अर्थात् रविकक्षायां कबिन्दुतो गर्भक्षितिजाद् रविः दृश्यते। गोक इत्यनेन दृश्यांशपदेन तावत् व्यवह्रियते। यदि एतस्य संसाधनम् अस्माभिः क्रियते यत् स्थिताम् अस्यां गर्भक्षितिजाधो भागे रविकक्षायां कपर्यन्तं रविर्दृश्यते गर्भक्षितिजात् दृश्यांशज्ञानवशेन दृष्टिसमुन्नतिः साध्यते। तत्र दृश्यः क भूबिम्बस्पर्शरेखा दृष्टस्थानात् बोध्या, अस्याः समानान्तरा भूनरेखा कार्या। अनेन प्रकारेण कोग अर्थात् दृश्यांशः बराबर द्वि इति पदेन द्वितुल्यमेव भवति। अनेन प्रकारेण यदि त्रैकोणमितिकसम्बन्धेन त्रिभुजे अनुपातः क्रियते तर्हि कोटिकर्णयोः ज्ञानं विना एतस्य संसिद्धिः न कर्तुम् अस्माभिः शक्यते चेत् भूव्यासदलादीनां दृग्गौचादीनाम् अत्र यदि गणितक्रिया विचारः क्रियते चेत् एवं दृग्गोचौ विलोमेन दृश्यांशमपि साध्यते।
अनेन पूर्वोक्त यथा भवतां समक्षं दृश्यते तल्लक्षणेन यथा यथा दृश्यांशः अधिकः तथा तथा दृष्टि समुन्नतिरपि अधिका जायते इति प्रत्यक्षमेव वर्तते। अत्र यदि दृश्यांशः चतुर्विंशति अंशाः येषां कृते तेषां सततं रविदर्शनं नाडीवृतात् दिनांश परिमितं रविर्गमनात् एतद्वशेन वा दृष्टि समुन्नतिः तद्वशेन सततं रविदर्शनं भवत्येव। पूर्वस्वरूपे दृश्यांश स्थाने चतुर्विंशति स्थापनेन तावत् उच्छन्न कलादीनां ज्ञानं भूव्यासदलादीनां दिगौच्चादीनां संसाधनवशात् फलकरणयोः वशाच्च यथा भवतां समक्षं गणितीयस्वरूपं प्रदर्श्यते अनेन प्रकारेण अनेन गणित प्रक्रियया च दीनांश मितदृश्यांशवशेन या दृष्टिः समुन्नतिः तद्वशेन सततं रविदर्शनं भवति। अर्थात् ब्रह्मा तु अतिदूरगतः, अतः ब्रह्मणा स्थानं मेरौ स्वीकृतं वर्तते। तेनैव कारेण भूमेः सकाशात् अतिदूरे ब्रह्मणस्थितौ आप्रलयं सर्व रविदर्शनं सम्भाव्यते। यथा उक्तं यदति दूरगतः दुर्हिणः चिते सततम् आप्रलयं रविमुच्यते भवति तावदयं शैत्यश्च तद्युगसहस्रमितं दिनसंविद। अतिदूरगतत्वात् द्रोहिणः आप्रलयं यावत् सर्वेषामपि स्थितीनां सन्दर्शनं करोति, अतस्मादेव कारणात् तेषां दिनं प्रमाणं यावत् आप्रलयं यावत् दिनमेव भवति। इदमेव तावत् मुख्यरूपेण तावत् आचार्यभास्करेण स्वीकृतं प्रतिपादितं च वर्तते अयं सिद्धान्तविशेषः। यदि अस्माभिः विचार्यते सारल्येन तावत् पाठस्यास सारांशिका कीदृशा वर्तते, कथं च अस्माकं शास्त्रे विषयेऽस्मिन् लाभो भविष्यति, अनेन पाठेन कः लाभः तावत् भविष्यति, किं किं च प्रतिपादितम् अत्र वर्तते चेत् प्रायशः ब्रह्मणः दिनस्य आवश्यकता सिद्धान्तग्रन्थेषु ग्रहणाम् आनयनार्थं भवति, कथं मया पूर्वमेव प्रतिपादितं सर्वमेव मानं तावत् को अहनि ब्रह्मणो अहनि ब्रह्मदिवसप्रमाणेव प्रतिपादितं वर्तते, कल्पप्रमाणेव प्रतिपादितं वर्तते। एतत् ज्ञानं विना तस्य संसिद्धिः अस्माभिः न कर्तुं शक्यते यस्य प्रतिपादनम् अत्र लभते। एवमेव ब्रह्मदिनादौ सृष्टिः, ब्रह्मदिनान्ते च लयः स्वकृतः वर्तते, अनेनोर्मध्ये एव सृष्टिक्रमः प्रचलति। सृष्टि समुन्नतिः कदा भवति, सृष्ट्याः अन्तो कदा भवितुम् अर्हति, तावत् ब्रह्मदिनादारभ्य ब्रह्मदिनान्तयोर्मध्ये एव सृष्टिक्रमः प्रचलति, तावत् एतस्य उपलब्धिः अत्र भवति। एवमेव ब्रह्मदिनप्रमाणं कल्पप्रमाणं स्वीकृतं वर्तते, अर्थात् यथा दिवसप्रमाणं तथैव सर्वरि प्रमाणमपि प्रतिपादितं वर्तते। तावत् अहोरात्रयोः मानं तत्र सहस्रयुगद्वयपरिमितमेव स्वीकृतं वर्तते। एवं च ब्रह्मदिनप्रमाणं कल्पप्रमाणात्मकं भवति, सर्वरि अपि भवति, एतस्य संसिद्धिः न जायते। यदि विचार्यते चेत् एतद् महद्दिनं कथं ब्रह्मणः स्वीकृतं वर्तते, ब्रह्मदिनप्रमाणम् एतत् विस्तृतं कथं भवितुं शक्नोति, कथं च लभते चेत् किं भवति, आप्रलयं रविदर्शनात् ब्रह्मणः दिनप्रमाणम् एतद् विस्तृतं भवति। अर्थात् प्रलयकालं यावत् रविर्दर्शनं स ब्रह्मा करोति, कल्पितब्रह्मा करोति, अतस्मादेव कारणात् तस्य दिनम् आप्रलयं भवति। अतस्मादेव कारणात् एतस्य कालखण्डम् अतीव महत्तत्वत् स्वीकृतं वर्तते। एवमेव ब्रह्मण आयुषः प्रमाणं तेन एव मानेन शतवर्षात्मकं स्वीकृतं वर्तते। पश्यन्तु तावत् यथा मानवस्य गणना ज्योतिषशास्त्रे प्रतिपादितं वर्तते यत् वर्ष शतायुः स्यात्, शतमन्यु शरदो वन्दि देवः इत्यादि श्रुतिषु यत् प्रतिपादितं वर्तते, तथैव ब्रह्मण आयुषः प्रमाणमपि अस्माकं ज्योतिषशास्त्रे स्वीकृतं वर्तते। अनेनैव क्रमेण ब्रह्मणः परिकल्पना तावत् ज्योतिषशास्त्रे कालगणनार्थमेव स्वीकृतं वर्तते। ब्रह्मा कश्चित् जगतः सृष्टिकर्ता वर्तते, स तु कालात्मकः एव ब्रह्मते, अतः एव नमः कालात्मब्रह्मणे इत्यादि पदेन अस्माकं शास्त्रे मङ्गलाचरणमपि प्रतिपादितं वर्तते। कालस्वरूपमिदं ब्रह्म वर्तते, कालखण्डस्यैव तावत् प्रतिनिधित्वं करोति अयं ब्रह्मविशेषः। पाठेऽस्मिन् सारल्येन मया ब्रह्मदिनप्रमाणं
उपस्थापितं मन्ये तावत्। अतः अत्रैव मया विरम्यते जयतु भारतं जयतु संस्कृतम्।